प्रणामः आचार्य। हरि ओम छात्राः, प्रणामः। अस्ति सर्वं कुशलं? प्रथमं प्रार्थनां कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। व्याकरणस्य अवधिः अस्ति। सर्वेषां हार्दं स्वागतम्। अद्य वयं सन्धिप्रकरणे विसर्गसन्धिं पश्यामः। विसर्गसन्धिविषये ज्ञानं प्राप्नुमः। यथा पूर्वम् उक्तं मया, सन्धिषु प्रधानतया प्रकारत्रयमस्ति। अच्सन्धिः, हल्सन्धिः, विसर्गसन्धिः अथवा स्वाधिसन्धिः इति। अच्सन्धिः नाम स्वरसन्धिः, हल्सन्धिः इत्यस्य व्यञ्जनसन्धिः इत्यर्थः। पुनः स्वादिसन्धिः अथवा विसर्गसन्धिः इति नाम अस्ति तृतीयः प्रकारस्य। अच्सन्धिमध्ये पूर्ववर्ण परवर्ण द्वौ अपि स्वरवर्णौ भवतः। व्यञ्जनसन्धिमध्ये पूर्ववर्णः व्यञ्जनाक्षरं भवति, परवर्णः स्वराक्षरं वा व्यञ्जनाक्षरं वा भवेत्। विसर्गसन्धिमध्ये केवलं पूर्ववर्णः विसर्गः भवति, परवर्णस्थाने स्वराक्षराणि भवन्ति अथवा व्यञ्जनाक्षराणि भवन्ति। अद्य वयं विसर्गसन्धिविषये सम्यक् ज्ञानं प्राप्नुमः। विसर्गात् परं यदि स्वर अक्षराणि अथवा व्यञ्जनाक्षराणि भवन्ति, पूर्ववर्णस्थाने विसर्गः भवेत्, परवर्णस्थाने स्वरवर्णाः अथवा व्यञ्जनवर्णाः वा भवितुम् अर्हन्ति। तदा किं भवति? तत्र आदेशाः भवन्ति। सामान्य आदेशः अर्थात् विसर्गस्य स्थाने एते आदेशाः भवन्ति। प्रप्रथम आदेशः भवति सकारादेशः, द्वितीयः आदेशः उकारादेशः भवति, तृतीयः भवति लोपादेशः अथवा विसर्गः लुप्यते, विसर्गः लोपत्वं प्राप्नोति। चतुर्थः आदेशः भवति तुरीयः आदेशः, रेफादेशः। रेफः नाम विसर्गस्य स्थाने र इति अक्षरम् आगच्छति। अहं कानिचन उदाहरणानि दास्यामि। सकारादेशः कथं भवति इत्युक्ते, पश्यन्तु, अत्र नमः ते इत्यस्ति, तत्र विसर्गस्य स्थाने स इति अक्षरम् अस्ति, तदा नमस्ते इति अभवत्। द्वितीयप्रकारे नमः नमः इत्यस्ति, तत्र विसर्गस्य स्थाने उकारादेशः भवति, उकारः ओ इति भवति, गुणत्वं प्राप्नोति, तदा नमो नमः इति भवति। तृतीयः भवति लोपः। तत्र शिवः इति उदाहरणं दर्शयामि। शिव इति विसर्गः अदर्शनत्वं प्राप्तः, अदर्शनमेव लोपः, विसर्गः अत्र लोपत्वं गतः। तुरीयः प्रकारः भवति रेफः। गुरुः देवः इति उदाहरणे विसर्गस्य रेफत्वं भवति, विसर्गस्य स्थाने ऋ इति भवति, गुरुर्देवः। विसर्गसन्धेः अवगमनात् पूर्वं भवन्तः सूत्ररूपेण एतान् विचारान् जानन्तु। यथा विसर्ग प्लस् कर्कश इस् स, नाम विसर्गस्य स्थाने स भवति इत्यर्थः। पूर्ववर्णस्य स्थाने एते भवन्ति इति चिन्तयन्तु। पुनः विसर्ग प्लस् कर्कश इस् स। द्वितीयं सूत्रम् अह प्लस् अ और मृदु इस् ओ। विसर्गस्य स्थाने ओ, अह प्लस् अ और मृदु इस् ओ। तृतीयं भवति अह प्लस् अच् एक्स्क्लूडिंग अ, अकारः न भवेत् तत्र। अह प्लस् अच् एक्स्क्लूडिंग अ इस् इक्वल्स् टु लोपः। अग्रिमं सूत्रम् आह प्लस् अच् और मृदु इस् लोपः। पुनः लोपस्य द्वितीयं सूत्रम् आह प्लस् अच् और मृदु इस् लोपः। पुनश्च इच् विसर्गः प्लस् अच् और मृदु इस् रेफः। पुनः एकवारम् इच् विसर्गः, इच् अक्षरानन्तरम् अत्र
अ अथवा आ वर्णौ न भवतः अ आ वर्णौ विहाय इतरस्वराः भवेयुः। इच् नाम अ आ वर्णौ विहाय इतरस्वराः तत्र भवेयुः। अनन्तरं स्वराक्षराणि अथवा मृदुव्यञ्जनानि भवन्ति चेत् विसर्गस्य स्थाने रेफादेशः भवति। तत् सूत्ररूपेण वदामः इच् विसर्ग प्लस अच् और मृदु इस् रेफा। एतत् भवन्तः पञ्चवारं पठन्तु, कण्ठपाठं कुर्वन्तु। इदानीं कर्कशव्यञ्जनानि कानि मृदुव्यञ्जनानि कानि इति पश्यामः। संस्कृते वर्गीयव्यञ्जनानि अवर्गीयव्यञ्जनानि इति विभागद्वयम् अस्ति। वयं सामान्यतः वर्गीयव्यञ्जनानि अवर्गीयव्यञ्जनानि इति नाम्ना कथयामः। तत्र वर्गीयव्यञ्जनानि अवर्गीयव्यञ्जनानि इति भवेत्। अस्तु, वर्गीयव्यञ्जनानां प्रथम द्वितीय अक्षराणि यानि भवन्ति तानि सर्वाणि कर्कशव्यञ्जनानि। क ख च छ ट ठ त थ प फ इति। पुनः अवर्गीयव्यञ्जनानि यानि सन्ति तत्र श ष स इति अक्षराणि कर्कशव्यञ्जनानि भवन्ति। मृदुव्यञ्जनानि प्रत्येकं वर्गस्य तृतीय चतुर्थ पञ्चमाक्षराणि ग घ ङ ज झ ञ ड ढ ण द ध न ब भ म। पुनः अवर्गीयव्यञ्जनेषु ह य व र ल एतानि अक्षराणि मृदुव्यञ्जनानि भवन्ति। एवं कर्कशव्यञ्जनानि 13 भवन्ति, मृदुव्यञ्जनानि 20 सन्ति। एतत् स्मरन्तु। इदानीं प्रत्येकं सूत्रं स्वीकृत्य वयम् उदाहरणानि पश्यामः। विसर्ग प्लस कर्कश इस् स, विसर्गस्य स्थाने सकारादेशः भवति। पश्यन्तु, विसर्गः अस्ति, विसर्गात् परम् अहं कर्कशव्यञ्जनानि लिखामि। क ख च छ ट ठ त थ प फ श ष स इति। इदानीं किं भवति? विसर्गस्य स्थाने स भवेत् खलु? किन्तु अत्र विशेषः अस्ति। कः विशेषः इत्युक्ते विसर्गात् परं क ख अथवा प फ एते वर्णाः भवन्ति तदा सकारः न भवति। कथं? विसर्गात् परं क ख इति वर्णो भवतः तदा जिह्वामूलीयः इति अयोगवाहेषु अन्यतमः भवति। उदाहरणं काकः प्लस काकः। पश्यन्तु, योजयामः। अत्र विसर्गात् परं क इति अक्षरम् अस्ति, तदा किं भवति? काकः काकः इति वयं कथयामः। एवमेव विसर्गात् परं प फ इति वर्णो भवतः यदि तदा सकारादेशः न भवति। उदाहरणम् एतस्य उपध्मानीयः इति वयं कथयामः। उपध्मानीयः इति प्रकारः भवति। उदाहरणं पिकः प्लस पिकः। अत्र पश्यन्तु, पिकः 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 उपध्मानीयः। आङ्ग्लभाषायां एफ् इति अक्षरमस्ति, तथा उच्चारणं भवति। केवलम् अत्रैव यदि उपध्मानीयः भवति तदा तथा उच्चारणं भवति। काकः काकः जिह्वामूलीयः, पिकः पिकः उपध्मानीयः। अत्र सकारादेशः न भवति। अग्रिमं पश्यामः। पुनः विसर्गात् परम् इदानीं च छ ट ठ त थ श ष स इति अक्षराणि योजयामि। तदा किं भवति? विसर्गात् परं च छ इति वर्णौ यत्र भवतः अथवा श इति वर्णः भवति तदा किं भवति पश्यामः? सकारादेशः भवति। पुनश्च सकारः शकाररूपेण परिणमते। किमर्थं? श्चुत्वं भवति तत्र। उदाहरणं बालः प्लस चलति। पश्यन्तु, विसर्गात् परं च इति अक्षरमस्ति। च इति अक्षरं कर्कशव्यञ्जनमस्ति। सकारादेशः भवति। सकारादेशानन्तरं शकारः भवति, श्चुत्वम्। एवं बालश्चलति उदाहरणं सिद्धम्। अग्रिमम् उदाहरणमस्ति। विसर्गात् परं शकाराक्षरं भवति चेत् तत्रापि सकारादेशः। उदाहरणम् अहं स्वीकरिष्यामि। श्चुत्वं भवति नमः शिवाय इति उदाहरणम्। अत्र विसर्गस्य स्थाने
पश्यन्तु सकारः भवति, सकारः शकारः भवति। किमर्थं? श्चुत्वं भवति, अग्रिमाक्षरं शकारः अस्ति, अतः नमः शिवाय इति सिद्धं भवति। अग्रे पश्यामः, विसर्गात् परम् इदानीं टठ तथ ष अक्षराणि अथवा स अक्षराणि भवन्ति, तदा किं भवति इति पश्यामः। अस्तु, विसर्गात् परं टठ अथवा ष अक्षराणि भवन्ति चेत् सकारादेशः भवति, सकारः षकाररूपेण परिणमते, तं वयं ष्टुत्वम् इति कथयामः। तं क्रमं ष्टुत्वम् इति कथयामः। उदाहरणं, जनः टीकते, अत्र विसर्गानन्तरं कर्कशव्यञ्जनमस्ति, ट इति सकारादेशः भवति, षकारादेशः भवति, तत्र जनष्टीकते इति सिद्धं भवति। विसर्गात् परं षकारस्य उदाहरणं पश्यामः। स इति अक्षरं भवति विसर्गस्य स्थाने, सकारः षकाररूपेण परिणमते, ष्टुत्वं यथा पूर्वं। चतुः षष्टिः इति उदाहरणम्, अत्र विसर्गात् परं ष इति अक्षरं कर्कशव्यञ्जनमस्ति, सकारादेशः, ष्टुत्वञ्च भवति। अत्र चतुष्षष्टिः इति रूपम्। अग्रिमम् उदाहरणं स्वीकरिष्यामि। विसर्गात् परं कर्कशव्यञ्जनमस्ति चेत् सकारादेशः भवति इति सूत्रमनुसृत्य विसर्गात् परं तथ पुनः स, एतानि त्रीणि अक्षराणि सन्ति। इदानीं कर्कशव्यञ्जनेषु तानि अक्षराणि स्वीकृत्य उदाहरणानि दर्शयामि। पश्यन्तु, विसर्गात् परं तथ अथवा स भवति चेत् सकारादेशः भवति, तदा सकारः तथा एव तिष्ठति। नमः प्लस् ते इति उदाहरणं पश्यन्तु। विसर्गात् परं त इति अस्ति, तत्र सकारादेशः भवति, तदा नमस्ते इति रूपम्। विसर्गात् परं सकारः भवति चेत् किं भवति इति उदाहरणं दर्शयामि। सकारादेशः भवति, उदाहरणमस्ति चतुः सप्ततिः, चतुस्सप्ततिः इति सकारः तथा एव तिष्ठति, परिवर्तनं न भवति। यथा पूर्वं श्चुत्वेन ष्टुत्वेन परिणामं प्राप्नोत्, तथा अत्र न भवति। अस्तु, इदानीं वयं विसर्गसन्धेः द्वितीयं सूत्रं स्वीकुर्मः। अह प्लस् अ और मृदु इस् ओ इति भवति। उकारादेशः नाम ओ इत्येव दृश्यते। तत्र अह इति अक्षरमस्ति, तस्मात् विसर्गः अस्ति, अनन्तरं अ अथवा मृदुव्यञ्जनानि ग घ ङ ज झ ञ ड ढ ण द ध न ब भ म ह य व र ल, एतानि अक्षराणि मृदुव्यञ्जनानि। इदानीं प्रत्येकं स्वीकृत्य अहं सोदाहरणं विवरणं करिष्यामि। पश्यन्तु, अत्र अकारः उकाररूपेण परिणमते। प्रप्रथमम् अकार उकार किं भवति इत्युक्ते ओ इति गुणवर्णः आगच्छति, ओ इति। अतः वयम् ओकाररूपं पश्यामः। तत्र नमः प्लस् अस्तु इति उदाहरणं स्वीकुर्वन्तु। विसर्गानन्तरम् अ इति अक्षरम् अस्ति, अत्र सकारादेशः न भवति। किमर्थं? कर्कशव्यञ्जनं नास्ति परवर्णस्थाने, अतः सकारादेशः न भवति। एतस्य सूत्रस्य अनुसारेण अत्र ओ इति भवेत् विसर्गस्य स्थाने, तदा किं भवति? नमो अस्तु। ओकारानन्तरम् अकारः अस्ति खलु, अतः तत्र पूर्वरूपमपि भवति नमोऽस्तु इति। इदानीं द्वितीयम् उदाहरणं स्वीकरिष्यामि। नमः प्लस् नमः इति। अत्र विसर्गानन्तरं न इति मृदुव्यञ्जनम् अस्ति। मृदुव्यञ्जनेषु अन्यतमः वर्णः अस्ति न इति। नमः प्लस् नमः, पश्यन्तु, ओकारादेशः। प्रथमम् उकारादेशः, उकारः ओकाररूपेण परिणमते, पुनश्च नमो नमः इति सिद्धं भवति। अस्तु छात्राः, अग्रिमं सूत्रं स्वीकरिष्यामि। अह प्लस् अच् लोपः। अत्र अकारस्य निषेधः अस्ति। अच् नाम सर्वाणि अक्षराणि, सर्वाणि स्वराक्षराणि भवन्ति खलु, किन्तु अस्वराक्षरं न स्वीकर्तव्यम् इति नियमः वदति। अह प्लस् अच् एक्स्क्लूडिङ्ग् अ इस् लोप इति अस्माकं सूत्रम्। तर्हि आ भवति चेत् शक्यते एव, चिन्ता नास्ति। केवलम् अकारस्य, ह्रस्व अकारस्य निषेधः अस्ति।
पश्यामः उदाहरणेन साकम्। अह प्लस आ इ उ ऋ लृ ए ओ ऐ औ इति सर्वान् स्वरवर्णान् अहं स्वीकृतवान्। अकारः नास्ति एव। अस्तु, तर्हि किं भवति इदानीम्? अह अक्षरानन्तरं यदि एते स्वरवर्णाः भवन्ति चेत् किं भवति इति पश्यामः। सोदाहरणं विसर्गः अस्ति खलु, लोपः भवति, तावदेव। उदाहरणं पश्यन्तु, शिवः प्लस् इति। अत्र विसर्गानन्तरं कर्कषव्यञ्जनाक्षरं नास्ति, अतः सकारादेशः नास्ति। अत्र विसर्गानन्तरम् अ अथवा मृदुव्यञ्जनमपि नास्ति, अतः ओकारादेशः न भवति। विसर्गानन्तरम् इ इति स्वराक्षरमस्ति, अतः अत्र लोपः भवति। शिव इति विसर्गस्य लोपः। लोपानन्तरं पुनः अच्छन्धिः कदापि न भवति। शिव इति शिवेति इति भवति वा? न। अत्र पुनः गुणसन्धिः इत्यादि स्वरसन्धयः न भवन्त्येव, सर्वथा न भवन्ति। पश्यन्तु, पुनः एकम् उदाहरणं स्वीकरिष्यामि। अर्जुनः प्लस् उवाच। अत्र अकारानन्तरं विसर्गः अस्ति, तदनन्तरं परवर्णस्थाने उकारः अस्ति। तर्हि अत्र अर्जुन उवाच इति विसर्गस्य लोपः एतस्य सूत्रस्य आधारेण एवं बहु सुलभतया वक्तुं शक्यते। अग्रे गच्छामि अहम्। अग्रिमं सूत्रमस्ति आह प्लस् अच् और मृदु इस् लोप। बहु सुलभतया सूत्रं स्मरन्तु, पुनः अत्र उपयोगं कुर्वन्तु। आह प्लस् अच् नाम सर्वे स्वरवर्णाः मृदुव्यञ्जनानि, सर्वाणि मृदुव्यञ्जनानि। भवन्तः स्मरन्त्येव, पुनः न दर्शयामि। अस्तु, इदानीं किं भवति? विसर्गस्य लोपः भवति, तावदेव। उदाहरणं पश्यामः। बालाः प्लस् आगच्छन् इति अस्ति खलु। अत्र बालाः इत्यस्ति, आकारानन्तरं विसर्गः, तदनन्तरं परवर्णस्थाने पुनः आकारः अस्ति, आ इति वर्णः अस्ति, अतः विसर्गस्य लोपः भवति। पश्यन्तु, अत्र बाला आगच्छन् इति पश्यन्तु, विसर्गः लोपः अभवत्। पुनः अत्र आ प्लस् आ इति भवति खलु, तत्र दीर्घसन्धिः भवति वा इति न चिन्तयन्तु। अहं यथा पूर्वम् उक्तवान्, विसर्गलोपानन्तरं पुनः अच्छन्धिः न भवति इत्येव समाधानम्। मृगाः धावन्ति, आकारानन्तरं विसर्गः, तदनन्तरं धा इति मृदुव्यञ्जनाक्षरम् अस्ति, अत्रापि विसर्गस्य लोपः भवति। मृगा धावन्ति इत्येव समस्तं पदम्। अग्रिमं सूत्रम् अहं दर्शयामि। इच् विसर्गः प्लस अच् और मृदु इस् रेफा। एतत् सूत्रं स्मरन्तु। इदानीम् उदाहरणानि पश्यामः। इच् अक्षराणाम् अनन्तरं नाम अ आकारो विहाय इतरस्वराक्षराणानन्तरं विसर्गः भवति। तदनन्तरम् एवं स्वराक्षराणि अथवा मृदुव्यञ्जनानि भवन्ति चेत् तदा विसर्गस्य स्थाने र इति अक्षरम् आगच्छति। पश्यन्तु, अतः एतस्य रेफ इति नाम, र इति अक्षरस्य रेफ इति नाम अस्ति। अत्र रेफादेश विसर्गसन्धिः भवति। गुरुः प्लस् अवदत् इति उदाहरणम्। अत्र पश्यन्तु, उकारानन्तरं विसर्गः अस्ति। उकारः इच् वर्णेषु अन्तर्भवति। इच् वर्णेषु अन्तर्भवति उकारः। उकारानन्तरं विसर्गः अस्ति, तद् अनन्तरम् अ इति स्वराक्षरमस्ति। इदानीं विसर्गस्य स्थाने र इति अक्षरं भवति। गुरुर् अवदत्, गुरुरवदत् इति पूर्णपदं सिद्धमस्ति, समस्तं पदं सिद्धमस्ति। गुरुः प्लस् देवः। अत्र पश्यन्तु, अत्रापि उकारानन्तरं विसर्गः, किन्तु परवर्णस्थाने मृदुव्यञ्जनवर्णः अस्ति। इदानीं गुरुर् इति रेफम् आनयामः, तदा किं भवति? गुरुर्देवः। रेफः दे इति अक्षरस्य उपरि दृश्यते। गुरुर्देवः। एवं छात्राः विसर्गसन्धिप्रकारान् ज्ञात्वा विसर्गसन्धिविभागं, विसर्गसन्धियोजनञ्च जानन्तु। संस्कृतेन सम्भाषणं कुर्वन्तु। वदामि संस्कृतं, नमामि भारतम्।
धन्यवादः आचार्य। धन्यवादः छात्राः, शुभं भूयात्।